हरिव ध्येयं सदा परिभवग्नमभीष्टदोऽहम् तीर्थास्पदं शिवभिरिन् चिनुतं शरण्यम् भृद्यार्तिहं प्रणतपालभवाब्धिपोतम् वन्दे महापुरुषते चरणारविन्दम् पुंशीविभूषितकरान्नवनीरदाभा पिताम्बरादरुणबिम्बफला धरोष्ठा पूर्णेन्दुसुन्दरमुखादरबिन्दनेत्रा कृष्णात् परं किमपि तत्त्वमहं न जाने नारायणं नमस्कृत्य नरं चैव नरोत्तमम् देवीं सरस्वतीं व्यासम् ततो जयमुदीरये अलङ्कारपुरी रम्य सिंहासनस्थम् ज स्फुरदिप्रदेशम् विधिनुदादिदेवै सदा स्तूयमानं समाधिस् भजे ज्ञानदेवम् जय जय श्रीराधारमण जय जय नवलकिशोर जय गोपी चित जै जै चोर प्रभो जय जय माखन चो बिहारी लाल की जय श्रीमन भागवत महापुराण की जय जय श्री राधे यदा मृदे कौरवश्रुञ्जयाना वीरेष्वतो वीरगतिं गतेषु नृकोदराविद्गदा विमर्श भग्नोरुदण्डे धृतराष्ट्रपुत्रे माता शिशूनां निधनं सुताना निशम्य परितप्यमाना तदा तां सान्त्वयन्ना किरीटमानीञ्चतामुञ्चतामेश ब्राह्मणो नितराम् गुरु मारोदिदस्य जननी गौतमीपतिदेवता यथामृतवत साता रोदिम्यश्रोमुखे मो ब्रह्मबन्धुर्न हन्तव्य मयैवो भय माम्ना तं परिपायन् शासनम् वपनं द्रविणादानं स्थानान् निर्यापनं तथा एष हि ब्रह्मबन्धूनां वधो नान्योऽस्ति दैहिकः पायी पायी मायोगि देवदेव जगत्पते नान्यम त्वद भयम् पश्ये यत्र मृत्युः परस्परम् पाहि माम पाहि माम पाहि माम प्रभो माझे रक्षण करा कोणती मातेने भगवान श्रीकृष्ण परमात्म्याची सव्वीस श्लोकामध्ये गोड अशी स्तुती केली नमसे पुरुषं त्वद्यं ईश्वरं प्रकृते परम् अलक्षं सर्वभूतानाम् अन्तर्बहिरवस्थितम् मायाजवनिका चन्द्रमज्ञा दोक्षजमव्ययम् न लक्षसे मूढदृशा नटो ना नाट्यधरो यथा तथा परमहंसानां मुनीनामलात्मना भक्तियोगविधानार्थम् कथं पश्ये महे श्रिय कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः विषान्महाग्ने पुरुषादर्शनात् असत्सभायां वनवासकृच्छ्रतः मृदे मुझे मृदेकमहारथाश्रतो द्रौण्यश्चतश्चा स्महरेभिरक्षितः विपदः सन्तु विपदह शश्व तत्र तत्र जगद्गुरो भवतो दर्शनं यत्सा अपुनर्भवदर्शनम् सदेवदेव भगवान् प्रतीक्षताम् कलेवरं यावदिदं हिनोम्यम् नोम्यं प्रसन्नः लसन् मुखाम्बुजो ध्यानपथ चतुर्भुजः या भागवतामध्ये भीष्मसुत्यसमन्ता इति मतिरूपकल्पिता वितृष्णा भगवती सात्वत पुंगवे विभुम्नि स्वसुखमुपगते क्वचिद् विहर्तुं प्रवाह भुवनकमनं कमालवर्णं रविकरगौरवराम्बरं दधाने वपुरलककुलाभुकामनाचं विजयसखेरतिरस्तु मे न भद्या युधितुरकरजविदुं रविश्वकतुलुलितश्रमभार्यलं कृतास्ते मम निशितशरैर्विवेद्यमान त्वचि विलसद्भवते स्तु कृष्ण आत्मा सपदि सचिवचो निशम्य मध्ये निजपरयोर्बलयोरथं निवेश हं महाराज हरिणाबन्धुरूपिणा येन मे परुतं तेजो देवविस्मापनं महा द्यूतं पानं स्त्रियस्सुना यत्रा धर्मशतुर्विदः अहो मया नीच नीचमनार्यवत्कृतम् निरागसी ब्रह्मणी गुढ तेजसी महामुनि शुकदेवजी त्या ठिकाणी प्रगट झाले पुत्रो अदृश्य लिंगो निजला बालिरवूत वेश अवधूत वेशामध्ये वेशा महामुनि शुकदेवजी प्रगट झाले बोल शुकदेवजी महाराज तत्राभवद्भगवान् व्यासपुत्रो यदृच्छया गामटमानोनपेक्षः अदृश्यलिङ्गो निजलाभतुष्टो वृतश्च बालैरवधूतवेशः पुरुषस्य यत्कार्यं म्रियमाणस्य सर्वथा वरियाने शते प्रश्न कृतो लोकहितं नृप आत्मवित्सम्मतपुंसा श्रोतव्यादिषु पर तस्माद् भारत सर्वात्मा भगवानीश्वरो हरी श्रोतव्यः कीर्तितव्यश्च स्मर्तव्यश्चेच्छताभयम् खट्वाङ्गो नाम राजर्षिर्ज्ञात्वा यत् ते निहायुष मुहूर्तात् गतवान् अभयं हरिम् जितासनो जितश्वासो जितसङ्गो जितेन्द्रिया स्थूले भगवतो रूपे मनसन्धारये धियः अकामः सर्वकामो मोक्ष काम उदारधी तीव्र संधारये मनसंधार महामुनी कुरुजींनी आता मंगलाचरण करायला प्रारंभ केला नम परस्मै पुरुषाय भूयसी सदुद्भवस्थान निरो गृहीतशक्ति त्रितयाय देहिना अन्तर्भवायनुपलक्ष्यवर्त्मनि यत्कीर्तनं यत् स्मरणं यदीक्षणं यद्वन्दनं यच्छ्रवणं यदर्हणम् लोकस्य सद्यो विदुनोति कल्मषं तस्मै सुभद्रश्रवसे नमो नमः तपस्विनो दानपरायशस्विनो मनस्विनो मन्त्रविद सुमङ्गला क्षेमं न विन्दन्ति विनाय दर्पणम् तस्मै सुभद्रश्रवसे नमो नमः ज्ञानं परमगुह्यं मे यद्विज्ञानसमन्वितं स्वरहस्यं तदङ्गं च गृहाणागदितं मया गदितं मया आणि भगवान विष्णूने ब्रह्मदेवाला चार श्लोकामध्ये ज्ञान दिलं त्याला चतुश्लोकी भागवत असं म्हणतात अहमेवा समेवाग्रे परम सदस पश्चा षेतसोऽस्म्यहम् स्वयं धनुर्द्वारि निधाय माया गतव्यतो या दुर्मानयानम् सुखाय कर्माणि करोति लोको न तैः सुखं वा वा विन्देत भूयस्तत एव दुःखम् यदत्र युक्तं भगवान् वदेन्नः तुष्टोऽहमद्यतव मानविमानदाया शुश्रूषया परमया परया च भक्त्या यो देहि नामयमतेव सुरोस्व वेक्षित समुचित क्षपितुं मदर्थी निर्विन्ना नितरा असत इन्द्रियदर्शना येन प्रपन्नादन्तमा प्रभो तं त्वागताहं शरणं शरण्यं सभो मम वीर्य भवन्ति भवन्तिरुद्धकर्णरसायना कथा तद्योषणादार्गवर्त्मनि श्रद्धारति भक्तिरनुक्रमिषति भगवन्तानि संत ओळखण्याकरता पाच लक्षणं सांगितली कशी असतात संत कितीक्षव कारुिका सुहृद सर्व देहिना अजात शत्रव शांता साधव साधुभूषण आणि सती माता म्हणते प्रजापतेस्ते सुरस्य सामप्रतम निर्यापितो यज्ञमहोत्सवज्ञ वयं च तत्रा विस्रामवाम ते यद्यर्तितामी विबुधा व्रजन्ति प्रजापतेस्ते श्वसुरस्य साम्प्रतम् अतस्तवोत्पन्नमिदयं कलेवरम् न धारयी से जगदसे मंदसो जुगुप्सी तोधर प्रचक्षते सद्य बोलो सती मैया भगवान शंकर मजे आशुतोषे क्षण रुष्टा क्षण तुष्टा तुष्टा रुष्टा क्षण क्षण जाये उत्तानपादस्य सुनीति सुरुचिस्तयो सुरुचिप्रेयसी पत्न्यो नितरां यत्सुतो ध्रुव तपसाराध्य पुरुषम् तस्यैवानुग्रहेण मे गर्भे त्वं सादयात्मानं यदिच्छसि नृपासनम् मातुः सपत्न्या सुदुरुक्ति विद्धः दण्डः तु यथा हित्वा मिषन्तं पितरं सन्नवाच जगाममातु प्ररुदन् सकाशम् दावलते बाला नाधुनाप्यवमानं ते सम्मानं वापि पुत्रकः लक्षयामा कुमारस्य सक्तस्य क्रीडनादिषु मुनय पदवीं यस्य निसङ्गेनोरुजन्मभिः न विदुर्मृगयन्तोऽपि तीव्रयोगसमाधिना यस्य यद्दैव विहितं स तेना सुखदुःखयोः आत्मानं तोषयन् देही तमसः पारमृच्छति सुरुच्याद्दुर्वचो न भिन्ने श्रयते हृदि तत्तातगच्छभद्रं ते यमुनायास्तटं शुचि पुण्यं मधुवनं यत्र सानिध्यं नित्यदा हरिः त्रिरात्रान्ते त्रिरात्रान्ते कपित्थ बदराशनः योऽता प्रविश मम वाचमिमां प्रसुप्ता सञ्जीवयत्यखिल स्वधाम्ना अन्यावशहस्तचरण श्रवण त्वगादि प्राणा नमो भगवते पुरुषाय प्राणानमो प्राणा नमो भगवते पुरुषाय तुम्ही देवाला जोडण्याचा प्रयत्न करा जग तुमच्याशी आपोआप जोडल्या गेले ಯ ಪ್ರಸನ್ನೋ ಭಗವಾ ಗುಣೈರ್ಮೈತ್ರೀ ತಸ್ಮೈ ನಮಂತಿ ಭೂತ ನಿಮ್ನ ಇವ ಸ್ವಯಂ ನಾಯ್ ಮಾರ್ಗೋ ಹಿ ಸಾಧುನಾ ಋಷಿ ಕೇಶನುವರ್ತಿ ಮೃತ್ಯೋರ್ಮೂರ್ ಪದ ದ आरोहात भूतम गृहं तर सनकादिकाने संपूर्ण शास्त्राचं सार सांगायला सुरुवात केली व सुनिश्चितो नृणा क्षेमास्य सद्र विमृशे शु तू आत्म व्यतिरिक्त आत्मनी दृढारतिर्निर्गुणी ब्रह्मणि चया प्राणा प्राणादारा सुता ब्रह्मन् गृहाश्च सपरिच्छदा राज्यं बलं महि इति सर्वं निवेदितम् शुक्रजी केचित् केवलया भक्त्या वासुदेवपरायणा अगं धुन्वन्ति निहार निहारमिव भास्कर जिह्वान भक्ति भगवद्गुणनामधेयम् चेतश्च न स्मरति तच्चरणारविन्दम् कृष्णाय नो नमती अक्षीर एकदा तानानय ध्वमसतो कृत क्रुत विष्णुकृत्या भगवान परमात्मा लवकरात लवकर प्रसन्न व्हावा याच्याकरता काय केलं पाहिजे तेव्हा नारद महर्षीने तीन सूत्र सांगितले आपण सुद्धा हे तीन सूत्र लक्ष देऊन ऐका या तीन सूत्राप्रमाणे जो आपलं जीवन बनवतो निश्चित भगवान परमात्मा त्याच्यावर प्रसन्न होतो दयया सर्वभूतेषु सन्तुष्ट्या येन केन वा सर्वेन्द्रियोपशान्त्या च तुष्यत्याशु जनार्दनः आं हरे तव पादैकमूल सा दासो भवितास्मि भूय मनस्मरेता सुपतेर्गुणास्ते गृणीत वा कर्म करोतु काय तत्साधु मन्ये सुरवर्य देहिना सदा समुद्विग्नधियाम सद्गृहान् हि त्वात्मपातं गृहमन्दकूपम् वनं गतो यद् गिरिवरो राजन् त्रिकुट इति विश्रुतः शिरोदेनावृत श्रीमान् योजनामुतमुच्छ्रितः सोऽन्तः सरसिरुबलेन गृहीत आर्तो दृष्ट्वा गरुत्मति हरिं ख उपात चक्रम् उत्क्षिप्य साम्बुजकरं गिरिमाह कृच्छ्रान् नारायणाखिल भगवन् नमस्ते अल्गुनस्यामले पक्षे द्वादशाहं पयोव्रतः अर्चयेदरविन्दाक्षं भक्त्या परमयान्वितः कथितो वंशविस्तारो भवता सोमसुर्ययोः राज्ञां चोभयवंशानाम् चरितं परमाद्भुतम् सत्यव्रतं सत्यपरं त्रिसत्यं सत्यस्य योनिं निहितं च सत्ये सत्यस्य सत्यमृत्यसत्यनेत्रं सत्या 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 सत्यात्मकं त्वां शरणं प्रपन्ना अथ सर्वगुणोपेत कालः परमशोभनम् नाम स्वामी प्रगट बोल नारायण भगवान की भुतं बालकमंबुजे क्षणम चतुर्भुज शंख गदार युधायुधन आपण वसुदेवजींचं आणि कृष्ण कन्हैयाचं स्वागत करणार आहोत कृष्णचन्द्र स्वागतं स्वागतम् आो आ कृष्णचन्द्र स्वागतं स्वागतम् स्वागतं स्वागतम्